अथ ऋग्वेदे सप्तमाष्टके षष्ठोऽध्यायः। अयं स यस्य शर्मन्नवोभिरग्नेरेधते जनिताभिष्टौ ज्येष्ठेभिर्यो भानुभिर्षूणां पर्येति परिवीतो विभावा यो भानुभिर्विभावा विभात्यग्निर्देवेभिर्ऋतावाजस्रः आयो विवाय सख्या सखिभ्यो परिहृतो अद्यो न सप्तिः ईशेयो विश्वस्या देववीतेरीशे विश्वायुरुषसोऽभ्युष्टौ आयस्मिन्मना हवींष्यग्नावरिष्टरतस्कभ्नादिशोषैः शोषेभिर्हृतो अर्कैर्देवां गच्छा रघुपत्वा जिगाति मन्द्रोः दासजुह्वा आयजिष्ठः सम्मिष्टो अग्निराजिगर्ति देवान् तमुस्रामिन्द्रन्नरेजमानमग्निं गीर्भिर्नमोभिराकृणुध्वम् आयं विप्रासो मतिभिर्गृणन्ति जातवेदसञ्जुह्वं सहानाम् संयस्मिन् विश्वावसूनि जग्मुर्वाजेनाश्वाः सप्तीवन्त एवैः अस्मे ऊतीरिन्द्रवाततमा अर्वाचीना अग्नः कृणुष्व अधाह्यग्ने मह्ना निषद्याः सद्यो जज्ञानो हव्यो बभूथ तन्ते देवासो अनुकेतमायन्नदावर्धन्त प्रथमास ऊमाः स्वस्ति नो दिवो अग्ने पृथिव्या विश्वायुर्धेः यजथाय देव सचेमहितवरस्म प्रकेतैरुष्याण उरुभिर्देव शंसैः इमा अग्ने मतयस्तुभ्यं जाता गोभिरश्वैरभिगृणन्ति राधाः यदा ते मर्तो अनुभोगमानड्वसो तथा नो मतिभिः सुजात अग्निं मन्ये पितरमग्निमापिमग्निं भ्रातरं सदमित्सखायम् अग्नेरनेकं बृहतः सपर्यन्त्यवि शुक्रं यजतं सूर्यस्य सिद्ध्रा अग्ने धियोः अस्मे सनुत्रीर्यन्त्राय सेदमानित्यहोता कृता वासरोहिदश्वः पुरुक्षुर्जुभिरस्माविर्भाममस्तु युभिर्हितं मित्रमिव प्रयोगं रत्नमृत्विजमध्वरस्य दारम् बाहुभ्यामग्निमायवो जनन्त भिक्षुहोतारण्यसाधयन्त स्वयं यजस्व दिवि देव देवान् किं ते पाकः कृणवदप्रचेताः यथा यज ऋतुभिर्देव देवानेवा यजस्व तन्वं सुजात भवा नो अग्ने वितोत गोपा भवा वयस्कृतनो वयोधाः रास्वाचनः सुमहो हव्यदातिन्द्रास्वोतनस्तन्वो अप्रयुच्छन् प्रकेतुना बृहदायात्यग्निरारोदसी वृषभोरोरवीति दिवश्चिदन्ताङ्गुपमाङ्गुदानळपामुपस्थे महिषो ववर्ध मुमोदगर्भो वृषभः ककुद्मानस्रेमा वत्सशिमीवाम् अरावीत् स देवताद्युज्यतानि कृण्वन् स्वेषु क्षयेषु प्रथमो जिगाति आयो मूर्धानं पित्रोरलब्धन्यध्वरे दधिरे सूरो अर्णाः अस्य पद्मन्नरुषेरश्वबुध्नारुतस्य योनौ तन्वो जुषन्त उष उषो हि वसो अग्रमेषि त्वय्यमयोरभवो विभावा ऋताय सप्तदशिषे पदानि जनयन् मित्रं तन्वे स्वायैः भुवश्चक्षुर्महरतस्य गोपा भुवो वरुणो यदृताय वेषि भुवो अपान्नवाज्जातवेदो भुवो दूतो यस्य हव्यं जुजोषः भुवो यज्ञस्य रजसष्टनेता यत्रा नियुद्भिः सदसे शिवाभिः दिवि मूर्धानन्ददिशे स्वर्षान् जिह्वामग्ने चकृषे हव्यवाहम् अस्य त्रितः क्रतुना पौरे अन्तरिच्छन्धेतिं पितुरे वैः परस्य सचस्य मानः पित्रोरुपस्थे जामिब्रुवाण आयुधानि वेति स पित्र्याण्यायुधानि विद्वानिन्द्रेषित आप्त्यो अभ्ययुध्यत। शीर्षाणम् सप्तरश्मिञ्जघन्वान् त्वाष्ट्रस्य चिन्निः ससृजे त्रितोगाः। भूरेदिन्द्र उदिनक्षन्तमोजो वा विनत्सत्पतिर्मन्यमानम् त्वाष्ट्रस्य चिद्विश्वरूपस्य को नामाचक्राणस्त्रीणि शीर्षापरावर्ग। आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। यो वः शिवतमो रसस्तस्य वाजयते हनाः उशतीरिव मातराः। तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः। शन्नो देवीरभिष्टय आपो भवन्तु पीडये संयोरभिस्रवन्तु नः। ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम्। अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवम्। आपः प्रणीतभेषजम् वरोधं तन्वे योक्ष सूर्यं दृशे। इदमापः प्रवहत यत्किञ्च दुरितं मयि यद्वाहमभिदुद्रोह यद्वा शेप उदाकृतम्। आपो अद्यान्मचारिषं रसेन समगस्महि वयस्वानग्न आगहितं मासं सृज वर्चसा। सस्पृशेस्तदपसो दिवानक्तं च सस्पृशेः वरेण्यक्रतोरहमा देवीरवसे हुवे। ओचित्सखायं सख्याववृद्ध्यान्तिरः पुरोचिदर्णवञ्जगन्वान् पितुर्नपातमादधेत वेदा अधिक्षमिप्रतरं दीध्यानः। न ते सखा सख्यं वष्ट्येतत्सलक्ष्मा यद्विषुरूपा भवाति। महस्पुत्रासो असुरस्य वीरादिवो धर्तारहुर्विया परिख्यन्। उशन्ति घाते अमृताः स एतदेकस्य चित्यजसंमर्त्यस्य। निते मनो मनसि धाय्यस्मे जन्युः पतिस्तन्वा अमाविविश्याः। न यत्पुरा च क्रमाकद्धनूनमृता वदन्तो अनृतं रपेम। गन्धर्वो अप्सुप्याः च जोषा सा नो नाभिः परमं जामितन्नौ। गर्भे नुनौ जनिता दम्पते कर्देवस्पष्टा सविता विश्वरूपः। न किरस्य प्रमिनन्ति व्रतानि वेदनावस्य पृथिवी उतद्योः। को अस्य वेद प्रथमस्यान्नः कनीन्द्रदर्शक इह प्रवोचत्। बृहन्मित्रस्य वरुणस्य धाम खलु प्रवाह नो वीच्यानृन्। यमस्य मायम्या अङ्काम आगन् समाने योनौ सहशेय्याय। जायेव पत्ये तन्वं विरिच्यां विचिद्गृहे वरच्छेव चक्रा। न तिष्ठन्ति न निमिषन्त्येते देवानां स्पश इह ये चरन्ति। अन्येन मदाहनो याहि दूयन्तेन विवृहरथ्येव चक्रा। रात्रेभिरस्माभिर्दशस्येत्सूर्यस्य चक्षुर्मुहुर्निमीयात्। दिवा पृथिव्या मिथुना सबन्धो यमीर्यमस्य विभृजादजामि। आघाता गच्छानुत्तरायुगानि यत्र जामयः कृणवन्नजामि। उपबर्बृहिवृषभाय बाहुमन्यमिच्छस्व सुभगे पतिं वद। किं भ्राताः सत्यजनाथं भवाति किमु स्वसायं निरतिर्निगच्छात्। काममोता बह्वे एतत्र पामि तन्वा मे तन्वां संविवृद्धि। न वा उते तन्वा तन्वां संववृच्यां पापमाहुर्यस्वसारं निगच्छात्। अन्येन मत्प्रमुदः कल्पयस्व न ते भ्राता सुभगे वष्ट्येतत्। पतोपतासि यमनैव ते मनो हृदयं चाविदाम। अन्या किल त्वां कक्ष्येव युक्तं परिष्वजाते रिपुजेव वृक्षम्। अन्यमूषु त्वय्यं यन्य उत्त्वां परिष्वजाते रिपुजेव वृक्षम्। तस्य वा त्वं मन इच्छा स वातबाधा कृणुष्व संविदं सुभद्राम्। तृषा वृष्णेः दुदुहे दोहसा दिवः पयांसि यह्वो हरितेरदाभ्यः। विश्वं स वेद वरुणो यथा धिया स यज्ञो यजतु यज्ञां ऋतून् रपत्कन्धर्वीरभ्याः च योषणा नरस्य नादे परिपातु मे मनाः। इष्टस्य मध्ये अदितिर्निधातु नो भ्राता नो ज्येष्ठः प्रथमो विवोचति। सोचिन्नु भद्रा क्षुमते यशस्वत्युषा उवासमनवे स्वर्वते। यजे मुषन्तमुषतामनुक्रमग्निं होतारं विदधाय जीजनन्। अधत्यन्द्रप्सं विभ्रं विचक्षणं विराभरदिशितस्येनो अध्वरे। यदि विशो वृणते तस्ममार्या अग्निं होतारमधीरजायत। सदा आसिरण्वो यवसे वपुष्यसे होत्राभिरग्ने मनुषस्वध्वरः। विप्रस्य वायच्छशमान उक्थ्यां वाजं ससवाङ्कुपयासि भूरिभिः। उदीरय पितराजाराभगमियक्षति हर्यतो हृत्तविष्यति। विभक्तिवन्यस्वपस्यते मखस्तविष्यते असुरो वेपते मति। यस्ते अग्ने सुमतिं मर्तो अक्षत्सहसः सूरो अतिसप्रशृण्वे। इषन्दधानो वहमानो अश्वैरासद्युमान् ममवान् भूषति द्यून्। यदग्न एषा समितिर्भवाति देवी देवेषु यजताय यत्र। रत्ना च यद्विभजासि स्वधावो भागं नो अत्र वसुमन्तं वीतात्। श्रुतीनो अग्ने सदने सधस्थे युक्ष्वार्थमृतस्य द्रवित्नुम्। आनो वह रोदसी देवपुत्रे मा किर्देवानामपभूरिहस्याः। द्यावा हक्षामा प्रसवे ऋतेनाभिश्रावे भवतः सत्यवाचा। देवो यन्मर्तान्यजथाय कृण्वन्सेदद्धोताः प्रत्यङ् स्वमसंयन्। देवो देवान् परिभूर्ऋतेन वहानो हव्यं प्रथमश्चिकित्वान्। धूमकेतुः समिधा भारुजीवो मन्द्रो होतानित्यो वाचा यदीयान्। स्वावृग्देवस्यामृतं यदीको रतो जातासो धारयन्त उर्वी। विश्वे देवा अनुदत्ते यदुर्गुर्दुहे यदेने दिव्यं घृतं वाः। अर्चामि वां वर्धायापो घृतस्नोद्या वा भूमि शृणुतं रोदसी मे। आहायत्यावो सुनीतिमयन्मध्वा नो अत्र पितराशिशीता। किं स्विन्नो राजा जगृहे कतस्यादिव्रतं च क्रमाको विवेद। मित्रश्चिद्धिष्माजुराणो देवान् शोको न यातामभिवाजो अस्ति। दुर्मन्वत्रामृतस्य नाम स लक्ष्मा यद्विषुरूपा भवाति। यमस्य यो मनवते सुमन्तग्नेतमृष्टबाह्यप्रयुच्छन्। यस्मिन् देवा विदधे मादयन्ते विवस्पतः सदने धारयन्ते। सूर्ये ज्योतिरदुर्मास्या अग्नोन्परिद्योतनिञ्जरतो अजस्रा। यस्मिन् देवा मन्मनि सञ्चरन्त्यवीच्ये वयमस्य विद्म। मित्रो नो अत्रादितिरनागान् सविता देवो वरुणाय वोचत्। शुभेनो अग्ने सदने सधस्थे युक्ष्वारथमृतस्य द्रवित्नुम्। आनो वह रोदसी देवपुत्रे मा किर्देवानामभूरिहस्याः। युजे वां ब्रह्मपूर्व्यं नमो निर्विश्लोकयेतु पथ्येव सूरेः। शृण्वन्तु विश्वे अमृतस्य पुत्राः ये धामानि दिव्यानि तस्थुः। यमे इव यतमाने यदैतं प्रवाहं भरन्मानुषा देवयन्ताः। आसीदतं स्वमुलोकं विदाने स्वासस्थे भवतमिन्दवेनः। पञ्चपदानि रुपो अन्वरोहं चतुष्पदे मन्वे विमृतेन। अक्षरेण प्रतिमिम एतामृतस्य नाभावति सम्पुनामि। देवेभ्यः कमवृणीत मृत्युं प्रदारीकमृतं नावृणीत। बृहस्पतिं यज्ञकृण्वदर्शिं प्रियायवस्तन्वा अम्रारिरेचीत्। सप्तक्षरन्ति शिशवे मरुत्वते पित्रे पुत्रासो अप्यवीवतन् धृतम्। उभे यजस्योभयस्य राजत उभेयते ते उभयस्य पुष्यतः। परे इवांसं प्रवदो महीरुभ्यः पन्थामनुपस्पशानम्। वैवस्वतम् सङ्गमनम् जनानां राजानम् हविषादुवस्य यमो नो गातुम् प्रथमो विवेदनैषा गव्योतिरवभर्तवावो यत्रा नः पूर्वे पितरः परेजुरेण जज्ञानाः पथ्या अनुस्वाः मातरे कव्यैर्यमो अङ्गिरोभिर्बृहस्पतिर्वृधानः यांश्च देवा वा पृथिव्ये च देवान् स्वाहान्ये स्वधयान्ये वदन्ति इमं यमप्रस्तरमाहि सीताङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्राः कविशस्ता वहन्त्वेनाराजन् हविषा मादयस्व अङ्गिरोभिरागहि यज्ञेभिर्यमवैरूपैरिहमादयस्व विवस्वन्तम् हुवेयः पिता तेऽस्मिन् यज्ञे बर्हिष्या निषद्य अङ्गिरसो नः पितरो न भग्वा अथर्वाणो भृगवः सोम्यासाः तेषाम् वयम् सुमतौ यज्ञियानामपि भद्रे सौमनसे स्याम प्रेहि प्रेहि पथिभिः पूर्वेभिर्यत्रा नः पूर्वे पितरः परेयो उपाराजानास्वधया वदन्तायमम् पश्यासि वरुणम् च देवम् सङ्गच्छस्व पितृभिः संयमेनेष्टापूर्तेन परमे व्योमन् हित्वायावत्यम् पुनरस्तमे सङ्गच्छस्व तन्वा सुवर्चाः अपेतवीतवि च सर्पदातोऽस्मा एतम् पितरो लोकमक्रन् अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्यवसानमस्मै अतिद्रवसारमेयौश्वानौ चतुरक्षौ शबलौ साधुना अथा पितॄन् सुविदत्राम् उपेहि यमेन ये सधमादं वदन्ति यौ ते श्वानौ यमरक्षितारौ चतुरक्षौ पथिरक्षे नृचक्षसौ ताभ्यामेनं परिदेहि राजन् स्वस्ति चास्मा अनमेवं च देहि पुरोणसामसुतृपाः उदुम्बलौ यमस्य दूतौ जरतो जनां मनो तावस्मभ्यं दृशये सूर्याय पुनर्दाता वसुमत्येह भद्रम् यमाय सोमं सुनुत यमाय जुहुता हविः यमं ह यज्ञो गच्छत्यग्निदूतो अलङ्कृतः यमाय कृतवद्धविर्जुहोदः प्रजतिष्ठत स नो देवेष्वायमद्दीर्घमायुः प्रजीवसे यमाय मधुमत्तमं राज्ञे हव्यं जुहोतन इदं न महर्षिभ्यः पूर्वजेभ्यः पूर्वेभ्यः पथिकृद्भ्यः त्रिकद्रुकेभ्यः पतति षडुर्वीरे कविबृहत् कृष्टुर्गायत्री छन्दांसि सर्वाता यम आहिता उदेरतामवर उत्तराः स उन्मध्यमाः पितरः सोम्यासाः असूयईयुरमृगानुमज्ञास्तेनो वन्तु पितरो हवेषु इदं पितृभ्यो नमो अस्पत्यये पूर्वासोय उपरासरीयो ये पार्थिवे रजस्यानिषत्ता ये वा नूनं सुप्रजनासु भिक्षु आहं पितॄन् सुविदत्राम् अविच्छिनपादं च विक्रमणं च विष्णोः बर्हिषदो ये स्वधया सुतस्य भजन्न विद्वस्त इहागमिष्ठाः बर्हिषदः पितर ऊत्या अर्वागिमावो हव्या च क्रमाजुषध्वम् तागतावसाशन्तमेनाथा नः शंयोररपो दधात उपभूताः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु तागमन्तु त इह श्रुवन्त्वधिब्रुवन्तु ते एवं तस्मान् आच्याजानुदक्षिणतो निषद्येमै यज्ञमभिगृणीत विश्वे माहिंसिष्टपितरः केन चिन्नो यद्वहागः पुरुषदाकराम आसेनासो अरुणीनामुपस्थे रयिं दत्तदाशुषेमग्राय पुत्रेभ्यः पितरस्तस्य वस्वः प्रयच्छत त इहोर्जं ददात येन पूर्वे पितरः सोम्यासो नो हिरे सोमपीठं वसिष्ठाः तेभिर्यमः संरराणो हवींषु प्रतिकाममत्तु एतादृशुर्ते भद्रा देहमानाहोत्रापितस्तोमकष्टासो अर्कैः आग्नेयाहि सुविदत्रेभिरर्वां सत्यैः कव्यैः पितृभिर्कर्म सत्यैः ये सत्यासो हविरदो हविष्पा इन्द्रेण देवैः सरथं दधानाः। आग्नेयाहि सहस्रं देववन्दैः परैः पूर्वैः पितृभिर्घर्मसद्भिः अग्निष्पात्ताः पितर एह गच्छत सदः सदः सदत सुप्रणीतयः अत्ता हवेंषि प्रयतानि परेष्यथा आरयिं सर्ववेदं दधातन त्वमग्न ईडितो जातवेदो वा अड्ढव्यानि सुरभेणि कृत्वे प्रादाः पितृभ्यः स्वधजाते अक्षन्नद्धित्तं देव प्रयता हवेंषि ये चेह पितरो ये च नेहयांश्च विद्मयाङ्कुचलप्रविद्मा तं वेत्थयजातवेदस्वधाभिर्यज्ञं सुकृतं जुषस्व ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवस्वधया मादयन्ते तेभिः स्वराळसुनीतिमेतां यथा वसन्तं मं कल्पयस्व मैनमग्ने विदहो माभिशोचो मास्यत्वचं चिक्षिपो मा शरीरम् यदा श्रुतं कृणवो जातवेदोऽथे मेनं प्रहिणुतात् पितृभ्यः श्रुतं यदा करसि जातवेदोऽथे मेनं परिदत्तात् पितृभ्यः यदा गच्छात्यसुनीतिमेतामथा देवानां वशनीर्भवाति सूर्यं चक्षुर्गच्छतु वातमात्माद्यां च गच्छ पृथिवीं च धर्मणा अपो वा आगच्छति तत्र ते हितमोषधेषु प्रतिष्ठाते अजो भागस्तपसा तन्तपस्वतन्ते शोचिस्तपतन्ते अर्चिः यास्ते शिवास्तन्वो जातवेदस्ताभिर्वहैनं सुकृतामुलोकम् अवसृज पुनरग्ने पितृभ्यो यस्ताहुतश्चरति स्वधाभिः आयुर्वसा न उपवेतु शेषः सङ्गच्छतां तन्वा जातवेदः यत्ते कृष्णस्य पुनः आतुरोदपिपीलः सर्पहुतवाश्वापदः अग्निश्च द्विश्वाजगदं कृणोतु सोमश्च यो ब्राह्मणाङ्गाविवेश अग्नेर्वर्म परिगोभिर्ययस्व सम्प्रोर्णुष्वपीवसा मेनसा च नेत्वा दृष्टुर्हरसा जलहृषाणो दधृग्विधक्षन्वर्यङ्खयाते इममग्ने चमसं मा विजिह्वरः प्रियो देवानामुत सोम्यानाम् एष यश्चमसो देवपानस्तस्मिन् देवा अमृता मादयन्ते क्रव्यादमग्निं प्रहिणोमि दूरं यमराज्ञो गच्छतु निप्रवाहः इहैवायमितरो जातवेदा देवेभ्यो हव्यं वहतु प्रजानन् यो अग्निः क्रव्यात् प्रविवेशवो गृहमिमं पश्यन् नितरं जातवेदसम् तं हरामि पितृयज्ञाय देवं स घर्ममिन्दात् परमे सधस्थे यो अग्निः क्रव्यवाहनः पितॄन्यक्षदृता वृथाः प्रेतु हव्यानि वोचति देवेभ्यश्च पितृभ्यः उषन्तस्त्वानिधेमह्युषन्तः समिधेमहि उषन्नुषदावह पितॄन् हविषे अत्तवे यन्तमग्ने समदहस्तमुनिर्वापया पुनः कियां वक्त्ररोहतु पाकदूर्वाव्यल्कषा शीतिके शीतिकावति ह्लादिके ह्लादिकावति पण्डूक्याः आसुसङ्गम इमं स्वा अग्निं हर्षय तष्टादुहित्रे वहतुं कृणोते तेनं विश्वं भुवनं समेति यमस्य माता पर्युह्यमाना महो जाया विवस्वतो ननाश अपागोहन्नमृतां मर्त्येभ्यः कृत्वे सवर्णामदुर्विवस्वते उताश्विनावभरद्यत्तदासेतजहादुत्वा मिथुना सरण्योः ऊषाद्वेदश्चावयतु प्रविद्वाननष्टपशुर्भुवनस्य गोपाः सत्त्वैतेभ्यः परिददत्पितृभ्योऽग्निर्देवेभ्यः सुविदत्रियेभ्यः आयुर्विश्वायुः परिपासति त्वा पूषा त्वा आपातु प्रपथे पुरस्तात् यत्रासते सुकृतो यत्र ते यजुस्तत्र त्वा देवः सविता दधातु पूषे मा आशा अनुवेद सर्वाः सो अस्माम् अभयतमेन नेषत् स्वस्तिया आधृणिः सर्ववीरो प्रयुच्छन् पुर एतु प्रजानन् प्रपथे पथामजनिष्टपूषा प्रपथे दिवः प्रपथे पृथिव्याः उभे अभिप्रियतमे सदस्थे आजपराजरति प्रजानन् सरस्वतीन्ये वयन्तो हवन्ते सरस्वती मध्वरे दायमाने सरस्वतीं सुकृतोः अह्वयन्त सरस्वती दाशुषे वार्यन्तात्। सरस्वती या सरथै ययाथ स्वधाभिर्ते विपितृभिर्मदन्ते आसद्यास्मिन् बर्हिषि मादयस्वानमेवा इषहादेह्यस्मे सरस्वती यां पितरो हवन्ते दक्षिणा यज्ञमभिनक्षमाणाः सहस्रार्घमिळो अत्र भागं राजस्पोषं यजमानेषु देहि आपो अस्मान् मातरः शुन्धयन्तु कृतेन नो कृतः पुनन्तु विश्वं हि प्रवहन्ति देवेरुदिदाभ्यः पूतलेवे द्रप्सश्च स्कन्दप्रथमाङ्गरुद्यो निमञ्चयो निमनुजश्च पूर्वाः समानयो निमनुसञ्चरन्तं द्रप्सञ्जुहोम्यनुसप्तहोत्राः यस्ते द्रप्सस्कन्दति यस्ते अंशुर्बाहुच्युतोधिषणाया उपस्थात् अध्वर्योर्वा परिवायः पवित्रात्तन्ते जुहोमि मनसा वषट्कृतम् यस्ते द्रप्सस्कन्नो यस्ते अंशुरवश्च यः परसृजा अयं देवो बृहस्पतिः सन्तं सिञ्चतु राधसे पयस्पतिरोषधयः पयस्वन्मामकं वचाः अपां पयस्पतिपयस्तेन मा सह शुन्दत परं मृत्यो अनुपरेहि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते प्रवेमिमानः प्रजां रेहि सोमोदवीरान् मृत्योः पदं योपयन्तो यदैतद्रागेय आयुः प्रतरं दधानाः आप्यायमानाः प्रजयाधनेन शुद्धाः पूता भवत यज्ञियासः इमे जीवा विवृतैराववृत्रं नभोद्भद्रा देवहोतिर्नो अद्य प्राञ्चो अगामधृतये हसायद्राघीय आयुः प्रतरं दधानाः इमं जीवेभ्यः परिधिं ददामि मैषान्नुगादपरो अर्थमेतम् शतं जीवन्तु शरदः पुरोचीरन्तरं मृत्युं दधतां पर्वतेन यथान्यनुपूर्वं भवन्ति यथ ऋतवर्तुभिर्यन्ति साधु यथा न पूर्वमवरोजहात्येवाधातरायूंषि कल्पयैषाम् आरोहतायुर्जरसं मृणाना अनुपूर्वं यतमानाय तिष्ठा इहत्प्रष्टाः सुजनिमा सजोषा दीर्घमायुः करति जीवसे एव इमा नारीरविधवाः सुपत्नीराञ्जनेन सर्पिषा संविशन्तु अनश्रवो नवीवाः सुरत्ना आरोहन्तु जनयो यो निमग्रे उदेष्मनार्यभिजेव लोकं गतासु मेतमुपशेषहेः हस्तग्राभस्य दिशोस्तवेदं प्रत्युर्जनितमभिसम्बबोध धनुर्हस्तादाददानो मृतस्यास्मे क्षत्राय वर्चसे बलाय अत्रैव त्वमिह वयं सुवीरा विश्वास्मृतो अभिमातीर्जयेव उपसर्पमातरं भूमिमेतामुरुम्बिरसं पृथिवीं सुषेवाम् पूर्णं व्रतायुपतिर्दक्षिणावतनेषा त्वा पातु निरृतेरुपस्थात् उच्छ्वञ्जस्पृथिविमानिवाचथा सोपायनास्मै भवसोपवञ्चना माता पुत्रं यथा सिजाभ्येनं भूम ऊर्णुहि उच्छ्वञ्जमाना पृथिवी सुतिष्ठतु सहस्रं मित उपहिश्रयन्ताम् ते गृहासो घृतश्च्युतो भवन्तु विश्वाहास्मै शरणाः सन्त्वत्र उत्ते स्तभ्नामि पृथिवीं त्वत्परीमल्लोकं विदधन्वो अहं ऋषम् एतां स्थूणां पितरो धारयन्तु तेऽत्रायमः साधना ते विनोतु प्रतीचीनेवामहरीश्वाः पर्णमिवादतुः प्रतीचीञ्जग्रभावादमश्वं रचनया यथा। इति सप्तमाष्टके षष्ठोऽध्यायः।